श्रीवेङ्कटेश महिषेश्रितकल्पवल्ली पद्मावती विजयतामिह पद्महस्ता। श्रीवेङ्कटाख्यधरणी भृगुपत्यकाया या श्रीशुकस्य नगरे कमलाकरे भूत्। भगवति जय जय पद्मावति हे भागवत निकर बहुतन भयकर बहुलोद्यमयम सत्मायति हे। भविजन भजनाशि भाग्यभयोराशि वेलातिकलोल विपुलतरोल्लोल वीचिलीलावहे। पद्मज भवजुवति प्रमुखामरजुवति परिचारक जुवति वितति सरति सतत विरचित परिचरण चरणाम्भोरुहे। अकुण्ठ वैकुण्ठ महाविभूतिनायिके अखिलाण्डकोटि ब्रह्माण्डनायिके श्रीवेङ्कटनायिके श्रीमति पद्मावती जया विजयी भव। क्षीराम्भोराशिसारैः प्रभवति रुचिरैर्यत्स्वरूपे प्रदीपे शेषान्येषा वृचीषाङ्गजनिषदसुधाकल्पदेवाङ्गनाद्याः यस्याः सिंहासनस्य प्रविलसति सदा तोरणम् वैजयन्ती। सेयम् श्रीवेङ्कटाद्रिप्रभुपरमहिषी भातु पद्मावती श्रीः। जय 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 जगदीश्वर कमलापति करुणारस वरुणालय वेले चरणाम्बुज शरणागत करुणारस वरुणालय मुरबाधन करबोधन सफलीकृत शरणागत जनतागम वेले। किञ्चिदुदञ्चित सुस्मित भञ्जित चन्द्रकलामद सूचित सम्पद विमल विलोचन जित कमलानन सकृतवलोकन सज्जन दुर्जन भेद विलोपन लीलालोले। शोभनशीले शुभगुणमाले सुन्दरभाले कुटिल निरन्तर कुन्तलमाले मणिवर विरचित मञ्जुलमाले पद्मसुरभिगन्धमार्तव मकरन्ध फलिताकृतिबन्ध पद्मिनी बाले। अकुण्ठ वैकुण्ठ महाविभूतिनायिके अखिलाण्डकोटि ब्रह्माण्डनायिके श्रीवेङ्कटनायिके श्रीमति पद्मावती जया विजयी भव। श्रीशैलानन्दसूरे सधवमुपवने चोरलीलाम् चरन्ति चाम्पेये तेन बद्धा स्वपतिमपरयत्तस्य कान्त्या सतीया। यस्या श्रीशैलपूर्णश्मशुरति च हरेस्तादभावम् प्रपन्नः। सेयम् श्रीवेङ्कटाद्रिप्रभुवरमहिषी भातु पद्मावती श्रीः। खर्वे भवदति गर्वे कृतगुरुमेर्वे शगिरिमुखोर्वे धरकुलदर्वे कररहितोर्वे धनशिखरोर्वे फणिपति गुर्वेश्वर कृतनामानुजमुनिनामाङ्कित बहुभूमाश्रयसुरधामालय वरनन्दन वनसुन्दर तरानन्द मन्दिरानन्द गुरुवरानन्द केलियुत निभृततर विहृतरद लीलाचोर राजकुमार निजपति स्वैरसह विहार समज निभृतोचित फणिपति गुरु भक्ति पाशवशंवद निगृहीता राम चम्पक निबद्धे भक्त जनावन बद्ध श्रद्धे भजन विमुख भविजन भगवदुपसदन समय निरीक्षण सन्तत सन्नद्धे भागधेय गुरु भव्यशेष गुरु बाहुमूलधृत बालिका भूते श्रीवेङ्कटनाथ वरपरिगृहीते श्रीवेङ्कटनाथ दातभूत श्रीशैलपूर्ण गुरुगृहस्नुषा भूते अकुण्ठ वैकुण्ठ महाविभूतिनायिके अखिलाण्डकोटि ब्रह्माण्डनायिके श्रीवेङ्कटनायिके श्रीमति पद्मावती जया विजयी भव। श्रीशैले केलिकाले मुनिसमुपगमेया भयात् प्राक् प्रजाता तस्यैवोपत्यकायाम् तदनुशुकपुरे पद्मकासादमध्ये प्रादुर्भूतारविन्दे विकजदलजये पत्युरुग्रैस्तमोभिः सेयम् श्रीवेङ्कटाद्रिप्रभुवरमहिषी भातु पद्मावती श्रीः भद्रे भक्तजनावननिन्दित्रे भगवद्दक्षिणवक्षो लक्षणलाक्षालक्षितमुदुपदमुद्रे भञ्जित भव्यनं चदरदलितदलमृदुलकोकणदमदविरसदरोर्धविन्याससत्यावदं जगर विराजदरिदर शरण भक्तगण निज चरण शरणीकरण भज वितरण निपुण निरूपण निर्निद्रमुद्रे उल्लसदूर्धधराभरकर शिखर जुगल शेखर निज मञ्जिम मदभञ्जन कुशल वदन विधुमण्डल विलोकन विदीर्ण हृदयता विभ्रमधर धन विदलित दल कोमल कमल मुकुल जुगल निरर्गल विरिर्गलत्कान्ति समुद्रे श्रीवेङ्कट शिखर सह महिषी निकर कान्तलीलावसर सङ्गत मुनि निकर समुदित बहुलतर भजल सतपसारकेलि बहुमान्ये श्रीशैलाधीश रचित दिनाधीश बिम्बरमाधीश विषय तपोजन्ये श्रीशैलासन्न शुकपुरी सम्पन्न पद्मसर उत्पन्न पद्मिनी कन्ये पद्मसरोवर्य रचित महाश्चर्य घोर रवश्चर्य श्रीशुकमुनि धुर्य कामिनवदान्ये मानव कर्मजाल दुर्मल मर्म निर्मूलन लब्ध वर्ण निज सलिल जवर्ण निर्जित दुर्वर्ण वज्रस्फटिक सवर्ण सलिल सम्पूर्ण सुवर्ण मुखरी सैकत सञ्जात सन्तत मकरन्द बिन्दु सन्तोह निष्यन्द सन्तालिता मन्दानन्द मिलिन्द वृन्द मधुरतर झुङ्कार खरुचिर सन्तत सम्पुल्ल मल्ली मालती प्रमुख व्रतति विदति कुन्द कुरवक मरुवक दमनकारि गुल्म कुसुम महिम घुम घुमित सर्वदिङ्मुख सर्वतो मुख महनीया मन्दमाकन्दा विरल नारिकेल निरवधिक क्रमुख प्रमुख तरुणिकर वीधि रमणीय विपुल तटोद्यान विहारिणे मञ्जुलतर मणिहारिणी महनीयतर मणिजिततरणि मकुट मनोहरिणी मन्दरतर सुन्दर गति मत्तमराल युवति सुगति मदापहारिणी करकण्ठ युवा कुण्ठ कण्ठनादकलं व्याहारिणी अकुण्ठ वैकुण्ठ महाविभूतिरायिके अखिलाण्डगोर ब्रह्माण्डनायिके श्रीवेङ्कटनायिके श्रीमति पद्मावती जया विजयी भव। यां लावण्यनदीं वदन्ति कवयः श्रीमाधवाम्बोनिधिम् गच्छन्तीं स्ववशं गतांश्च रसा जन्तोन्नयन्तीमपि यस्यामानननेत्रहस्तचरणाद्यङ्गानि भूषारुचीः अम्भोजान्यमलोज्ज्वलम् च सलिलं सा भातु पद्मावती। अम्भोरुहवासिनी अम्भोरुहासन प्रमुखाखिल भूतानुशासिनी अनवरदात्मनाथवक्षः सिंहासनाध्यासिनी अङ्घ्रियुगावतारपथ सन्तत सङ्गाहमान घोरतरा भङ्गुर संसार धर्म सन्तप्त मनुज सन्तापनाशिनी बहुल कुन्तल वदन मण्डल पाणिपल्लव रुचिर लोचन सुभग कण्डरा बाहुवल्लिका जघन नितम्ब मण्डलमय विदर शैवाल सम्पुल्ल कमल कुवलय कम्बु कमलिनी नालोत्तुङ्ग विपुल पुलिन शोभिनी माधव महार्णवगाहिनी महित लावण्य महावाहिनी मुखचन्द्र समुद्यत भारतल विराजमान किञ्चिदुदञ्चित सूक्ष्माग्रकस्तूरे तिलकशूल समुद्भूत भीति विशीर्ण समुज्झित सम्मुख भाग परिसर जुगल सरभस विसृमल तिमिर निकर सन्देह सन्दाय ससीमन्त कुन्तल कान्ते स्फटिकमणिमय कन्दर्पदर्पण सन्देह सन्दोहि सकल जन सम्मोहि फल फल विमल लावण्य ललित सतत मुदित मुदित मुखमण्डले। महितम् प्रतिम महिम मन्दहासा सहिष्णुतदुदय समुदित क्लमोदीर्णारुणवन्न विभ्रमद विडम्बित परिणत बिम्ब विद्रुम विलसदोष्ठयुगले परिहसित दरहसित कोकनद कुन्दनद मन्दर तरोद्गत्वर विसृत्वर कान्ति वीचि कमनीया मन्द मन्दहास सदन वदने समुज्ज्वलधर मणितर्चित तरणिताटङ्क निराटङ्क कन्दलित कान्तिपूर करम्बित कर्ण शष्कुलीवलये बहिरोपगत स्फुरणाधिगतान्तरङ्गण भूषण गण वदन कोश सदन स्फटिक मणिमय भित्ति शङ्काङ्कुररचन प्रतिफलित कर्णपूर कर्णावतंस ताटङ्क कुण्डल मण्डल निगनिकायमान विबल कपोल मण्डले निज भ्रुकुटी भटीभूतत्यष्टाक्ष सहस्राक्ष प्रभृति सर्वसुपर्वशोभन भ्रूमण्डले निटल फलक मुख मद तिलकच्छल विलोक कलोक विलोचन दोष विरचित विदलन मदन विधुमण्डल विकलित नासिका प्रणालिका निगूढ विस्तृत नासाग्र स्थूल मुक्ता फलच्छलाभिव्यक्त वदन बिल विलीन कण्ठ नालिकान्त प्रवृत्त ग्रीवा मध्योच्छ भागकृत विभाग ग्रीवागर्त विनिःसृत पृथुल विलस दुरोज शैल युगल निर्झर झरीभूत गम्भीर नाभिक्रदावगाढ विलीन दीर्घतर पृथुल सुधाधारा प्रवाह युगल विभ्रमाधारा विस्पष्ट वीक्ष्यमाण विशुद्ध स्थूल मुक्ता फलमाला विद्योदित दिगन्तरे सकलाभरण कला विलास कृत जङ्गम चिरस्थायि सौदामणि शङ्काङ्कुरे कनक रचना किङ्किणी कलनादिनी निज जनता गुण निज पति निकट निवेदिनी निखिल जनामोदिनी निज पति सम्मोदिनी मन्थरतनमेहि मन्दमिममेहि मजिमन आधेहि मम शुभमस्येहि मङ्गलमयि भाहि अकुण्ठ वैकुण्ठ महाविभूति नायके अखिलाण्डकोटि ब्रह्माण्ड नायके श्रीवेङ्कटनायके श्रीमति पद्मावती जया विजयी भव। जीयात् श्रीवेङ्कटाद्रि प्रभुवर महिषी नाम पद्मावती श्रीः जीयाच्चास्याः कटाक्षामुदर सरसिको वेङ्कटाद्रेरधीशः जीयात् श्रीवैष्णवाणी हतकुमद कथा वीक्षणैरेतनीयैः जीयाच्च श्रीसुकर्षेः पुरमनवरतम् सर्वसम्पत्समृद्धम् श्रीरङ्गसूरिणेदम् श्रीशैलानन्दसूरिवंश्येन भक्त्या रचितम् गद्यम् लक्ष्मीः पद्मावती समादत्ता।